ఉత్తమ ద్వాదశో ద్వాదశ్యాయ చాప్టర్ పన్నండ్ ఫలస్తుతి ఓ దౌవచీస్తమాం నిధ్యం స్తోష్యదే యిహం సకలాం పాదాం समशिष्याम्य संशयं मधुकैडवनाशं च महिषासूरखादनं कीर्तयिष्यन्ति वदं सुम्बनिशुम्भयोः अष्टं व्यां च चतुर्दश्यां नवं व्यां श्रोषयन्ति सैवये भक्त्या ममामाहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृधोत्तनशाबदः भविष्यदि न दारिद्र्यम् न न दस्य दस्यतो वानराजदः न सस्तनलतो यौघात् कदासिस्सम्भविष्यति तस्मात्मैधन्मासाद्भ्यं पडितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनमहद् उभसर्गानशेषां स्थु मघामारिसमुद्भवान् तदा त्रिविदमुद्भातं माघात्मीयं समयेन्ममा यद्वैदत्पठ्यदे संव्यं नित्यमायदने मम सदा न तद्विमोक्ष्यामि शानिध्यं तद्ध्रमे बलिप्र बलिप्रदाने पूजाय अग्निकार्ये मघोत्सवे सर्वं ममेधन्माहात्म्यम् उच्चार्यं श्राव्यमेव च ध्यानदा ज्ञानधावाभि बलिपूजां यदा कृतां प्रदिशिष्यां यहं प्रीत्या वग्निहोमं तथा घृतं शरत्काले महापूजा क्रियते या सवश्वार्षिः तस्यामैधन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यदि न संशयः श्रुद्ध्वा ममै धन्माघात्म्यं तदा सोद्भक्तयः सुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् विभवः संक्षयं ध्यान्दि कल्याणं नन्तते च कुलं पुंसाम् माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तदा दुःस्वप्नदर्शने ग्रहपीडासु शोक्रासु माकात्म्यं शृणुयान् उपसर्गाः समं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वनंदृष्टं पनमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घादभेदे चरुणां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषेणां बलघानिघरं परं पठनादेवनाशनं सर्वं मम धन्माघात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घदुभैश्च गन्तदीभैस्तदोत्तमैः विभ्राणां भोजनैरोमयै प्रोक्षणीयैरघर्निशम् अन्यैश्च विविधैर्बोहैः प्रदानैर्वःसरेणया प्रीतिन्मे क्रियते सास्मिन् सकृदुच्छरिदे सृते स्रुदं पापानी पापानि आरोग्यं प्रयच्छति रक्षां करोतु भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु सरिधं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिक् वैरिकृतं भयं पुंसन्नजायते युष्माबभिस्तुतयो याच्च या प्रमर्षिभिकृदाः ब्रह्मणा च कृदास्तास्तु अरण्ये प्रान्तरे वा दावाग्निपरिवारिदः दस्युभिर्वा वृतः शून्ये गृहीतो वा विशत्रुभिः सिंहव्याक्रानुयाधो वा वनेवा वनहस्तिभिः राज्ञा कृतेन साज्ञब्धो बन्धगतोऽपि वा आगूर्णिदो बाबाधेन स्थितबोधे महार्णवे पदत्सु साभिश्रेषु सङ्क्रामेऽभृसदारुणी षड्वबाधासु घोरासु वेदनाप्यदिधो धोबिवा स्मरन् ममैदच्छरिदं नरो मुच्छेदशङ्खडात् मम प्रभावासिंहात्या दस्य वो वैरनस्तधा धूरादेव पलायन्ते स्मरदश्रिदं ममा ऋषि उवाच यद्युक्त्वा सा भगवती चण्डिका चण्डविघ्रमा पश्यतां सर्वदेवानां तत्रैवान्द्र दीयत तेऽभिदेवानिरादङ्घा स्वाधिकारान् यदा पुरा यज्ञभागपुजः सर्वे शक्रोर्विनिहदारयः दैत्या सदेव्या निगदे शुम्भे देवरिभव्युदि मघोघ्रे दुलविघ्रमे च महावीर्ये एवं भगवती देवी सा निध्या वि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयेदं नोघ्यदे विश्वं सैव विश्वं प्रसूयते सा विज्ञानं तुष्टारुद्धिं प्रयच्छति व्याप्तं दयैधत्सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारीस्वरूपया शैवकाले महामारी शैव सुष्टिर्भवद्यजा स्थितिं करोतु भूतानां शैव काले, भूता काले सनाधनी भवकाले नृणां सैव लक्ष्मीर्बृद्धिप्रदा गृहे सैवा भावे तथा लक्ष्मीर्विनाशायो भजायते स्तुधा सम्भोजिदा पुष्पैर्गन्धदुभादिभिस्तधा ददाति वित्तं पुत्रां च मतिं धर्मे दधाशुभाम् ॐ जय जय श्रीमार्गण्डेयपुराणे शावन्निहे मन्वंतरे देवी महात्म्ये द्वादशो अध्यायः